वृषभाद्रीश्वरये वदैवतं नः फणिशैलाधिपये वदैवतं नः भगवान् वेङ्कटये वदैवतं नः श्री श्रीनिवास परदैवतं नः श्री श्रीनिवास परमं धनं नः श्री श्रीनिवास कुलदैवतं नः श्री श्रीनिवास परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मी करतलकमले सर्वदा दानलक्ष्मी दोर्दण्डे वीरलक्ष्मी हृदय सरसिजे भूतकारुण्यलक्ष्मी खड्गाग्रे सौम्यलक्ष्मी त्वयतु विजयतां सर्वसाम्राज्यलक्ष्मी श्रीर्वर्चस्वमायुष्यमारोग्यमाविध शोभामानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति।